नमस्ते प्रिय प्रेक्षकाः। अत्र अहं श्रीमद वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायस्य 40 आदौ श्लोकः एव पठामि। कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनाः, धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युदा। अथ श्लोकस्य पदच्छेदः। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः, धर्मे नष्टे कुलं कृष्णम् अधर्मः अभिभवति उदा। अथ श्लोकस्य अन्वयः। कुलक्षये सनातनाः कुलधर्माः प्रणश्यन्ति, धर्मे नष्टे कृष्णं कुलम् अधर्मः अभिभवति उदा। अथ श्लोकस्य सारांशः। यदि कुलनाशं संभवेत् तर्हि सनातनादि परम्पराधिष्ठित कुलधर्माः प्रणश्यन्ति विनश्यन्ति, धर्मनाशं भविष्यति तर्हि सर्वं कुलम् अधर्मं चरति च। धन्यवादः।